श्रीमद्वाग्भटविरचितम् अष्टाङ्गहृदयं सूत्रस्थानम् आयुष्काम्यमध्यायः। श्लोकः गुरोर्मन्दहिमस्निग्धश्लक्ष्णसान्द्रमृदुस्थिराः गुणाः ससूक्ष्मविशदा विंशतिः सविपर्ययाः। समासः गुरुर्मन्दहिमस्निग्धश्लक्ष्णसान्द्रमृदुस्थिराः गुरुः च मन्दः च हिमः च स्निग्धः च श्लक्ष्णः च सान्द्रः च मृदुः च स्थिरः च द्वन्द्वसमासः। ससूक्ष्मविशदाः सूक्ष्म च विशदः च ताभ्यां सह ये ते बहुव्रीहिसमासः। सविपर्ययाः विपर्यये सहिता ये ते बहुव्रीहिसमासः। अंतर्लिंगविभक्तिवचनानि गुरु उकारांत पुल्लिंग प्रथमा एकवचन मंदः अकारांत पुल्लिंग प्रथमा एकवचन हिमः अकारांत पुल्लिंग प्रथमा एकवचन स्निग्धः अकारांत पुल्लिंग प्रथमा एकवचन श्लक्ष्णः अकारांत पुल्लिंग प्रथमा एकवचन सान्द्रः अकारांत पुल्लिंग प्रथमा एकवचन मृदुः उकारांत पुल्लिंग प्रथमा एकवचन स्थिरः अकारांत पुल्लिंग प्रथमा एकवचन गुणाः अकारांत पुल्लिंग प्रथमा बहुवचन सूक्ष्मः अकारांत पुल्लिंग प्रथमा एकवचन विशदः अकारांत पुल्लिंग प्रथमा एकवचन। विशेषण विशेष्य विंशतिः विशेषणः गुणाः विशेष्य पदार्थः गुरु हेवी मंदः स्लो हिमः कूल स्निग्धः anxious श्लक्ष्णः फाइन सान्द्रः डेंस मृदुः सॉफ्ट स्थिराः स्टेबल गुणाः क्वालिटीज सूक्ष्मः सब्टल विशदाः क्लियर विंशति 20 विपर्ययाः अपोजिट्स। अन्वयः ससूक्ष्मविशदा गुरोर्मन्दहिमस्निग्धश्लक्ष्णसान्द्रमृदुस्थिराः सविपर्ययाः विंशति गुणाः भवन्ति। अर्थः इन सूक्ष्म and विशद form guru manda hima snigdha shlakshna sandra mrudu sthira are the gunas, and along with their opposite gunas there are 20 in numbers. धन्यवादः।